नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं भारतीयवैज्ञानिकाः इत्यस्य विषयस्य एकादशभागस्य विषये आलोचनां विधास्यामः। एकादशभागस्य विषयस्य नाम भवति माधवाकरः। तर्हि आयान्तु विषयारम्भं कुर्मः। आयुर्वेदचिकित्साक्षेत्रे माधवाकरस्य महत्वपूर्णस्थानमासीत्। अस्मिन् समये चरकसुश्रुतवाग्भट्टाः इत्यादयः मूलस्तम्भान् संस्थापितवन्तः। तत्समये माधवाकरः रोगाणां लक्षणं रोगाणां निदानक्षेत्रे मौलिकान्वेषणं कृतवान् आसीत्। आयुर्वेदाध्ययनचिकित्साभ्यां च महत्वपूर्णस्थानमावहति। माधवाकरः माधवाचार्य नाम्ना प्रसिद्धिमाप्नोत्। माधवाकर महोदयस्य पितुः नाम इंदुकरः अभवत्। तज्जन्म दक्षिणभारतस्य किष्किन्धाक्षेत्रे वर्तमान गोलकुण्डा इत्यस्मिन्नवस्थाने अभवत्। तस्य भ्रातुः नाम सायणः आसीत्। सायणः संस्कृतभाषायां ऋग्वेदभाष्यभूमिकायाः टीकाम् अरिरचत्। सा टीका महत्वपूर्णा वर्तते। टीकाकरणसमये माधवाकरः सायणस्य सहायताम् अनयत्। माधवाकरः धनिकः आसीत्। माधवाकरः बहुमुखी प्रतिभावान् अभवत्। माधवाकरस्य प्रसिद्धग्रन्थस्य नाम माधवाकरनिदानम् इत्यासीत्। अनेन साकं हिन्दुदर्शनं तथा धर्मज्योतिर्विज्ञानस्योपरि नैकानि पुस्तकानि सः व्यलिखत्। सायणः स्वज्ञानप्रतिभाभ्यां विजयनगरनरेशस्य हरिहरबुक्कस्य प्रधानामात्यः आसीत्। तेन सह स्वस्य प्रशासनिकयोग्यतायाः अपि परिचयं प्रादात्। अतः तत्समये सायणं वयं राष्ट्रीयसूत्रधारः इति वक्तुं शक्नुमः। प्राचीनायुर्वेदस्य ग्रन्थाधारेण ज्ञातुं शक्यते यत् माधवाकरस्य कालः नवमा अथवा दशमशताब्दी इति मन्यते। माधवाकरः वृद्धावस्थायां संन्यासम् अगृह्णत्। ज्ञानस्य कारणान् माधवाकरं विद्यारण्यः इत्याहुतवन्तः। तस्य कियज्ज्ञानमासीत् तथा केषु केषु विषयेष्वासीत् तत्तु निश्चेतुं नैव शक्यते। माधवाकरस्य चिकित्साविज्ञानस्य प्रसिद्धः ग्रन्थः रोगविनिश्चयः अथवा माधवाकरनिदानं भवति। अयं च ग्रन्थः आयुर्वेदचिकित्सापद्धतौ रोगलक्षणरोगनिदानयोः प्रप्रथमः विशालग्रन्थः भवति। ग्रन्थोऽयम् अद्यापि आयुर्वेद छात्राणां कृते पाठ्यते।
ग्रन्थेऽस्मिन् रोगाणां वर्णनं, रोगाणां कारणं, रोगाणाम् उपशमनम् इत्यादीनां विषये वर्णयामास। ग्रन्थोऽयं चेचकनाम्ना अपि उच्यते। अतः अनुमीयते यच्चरकसुश्रुतौ आश्रित्य ग्रन्थमेतम् अरिरचत। ग्रन्थमाश्रित्य अनेकाः टीकाः लिखिताः सन्ति। तस्य द्वे टीके प्रसिद्धे अभवताम् विजयाख्यति श्रीकण्ठदत्ते इति। अतः अद्य एतावत् पर्यन्तम् 11 भागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः 12 भागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।